द्वाविंशः सर्गः सेतुबन्धः अथोवाच रघुश्रेष्ठः सागरं दारुणं वचः अद्य त्वां शोषयिष्यामि सपातालं महार्णव शरनिर्दग्धतो यस्य परिशुष्कस्य सागर मया शोषिषतसत्त्वस्य पांसुरुत्पद्यते महान् मत्कार्मुकविसृष्टेन शरवर्षेण सागर पारन्तेऽद्य गमिष्यन्ति पद्भिरेव प्लवङ्गमाः विचिन्वन्नाभिजानासि पौरुषं वापि विक्रमं दानवालयसन्तापं मत्तो नाम गमिष्यसि ब्राह्मेणास्त्रेण संयोज्य ब्रह्मदण्डनिभं शरं संयोज्य धनुषिश्रेष्ठे विचकर्ष महाबलः तस्मिन् विकृष्टे सहसा राघवेण शरासने रोदसी सम्पफालेव पर्वताश्च चकम्पिरे तमश्च लोकमावव्रे दिशश्च न चकाशिरे परिचुक्षुभिरे चासो सरांसि सरितस्तथा तिर्यक् च सह नक्षत्रैः सङ्गतौ चन्द्रभास्करौ भास्करांशुभिरादीप्तं तमसा च समावृतं प्रचकाशे तदाकाशमुल्काशतविदीपितम् अन्तरिक्षाच्च निर्घाता निर्जग्मुरतुलस्वनाः प्रस्फुरुश्च घनादिव्या दिवि मारुतपङ्क्तयः बाभञ्जत तदा वृक्षान् जलदानुद्वहन्नपि आरुजंश्चैव शैलाग्रान् शिखराणि प्रभञ्जनः दिविस्पृशो महामेघाः सङ्गता स महास्वनाः मोमोचुर्वैद्युतानग्नींस्ते महाशनयस्तदा यानि भूतानि दृश्यानि चुक्रुषुश्च शनैः समम् अदृश्यानि च भूतानि मुमुचुर्भैरवस्वनं शिष्यरे चापि भूतानि सन्त्रस्तान् उद्विजन्ति च सम्प्रव्यथितिरे चापि न च पस्पन्दिरे भयात् स भूतैः सतोयोर्मिः सनागः सह राक्षसः सहसा भूत्ततो वेगात् भीमवेगो महोदधिः योजनं यति चक्राम वेलामन्यत्र सम्प्लवात् तन्तदा समतिक्रान्तं नातिचक्राम राघवः समुत्थातममित्रघ्नो रामो नदनदीपतिं ततो मध्यात् समुद्रस्य सागरस्वयमुत्थितः उदयन् हि महाशैलान्मेरोरिव दिवाकरः पन्नगैः सह दीप्तास्यैः समुद्रः प्रत्यदृश्यत स्निग्धवैदूर्यसङ्काशो जाम्बवानदभूषितः करत्कमल्याम्बरधरः पद्मपत्रनिभेक्षणः सर्वपुष्पमयीं दिव्यां शिरसा धारयन् सृजं जातरूपमयैश्चैव तपनीयविभूषितैः आत्मजानाञ्च रत्नानां भूषितो भूषणोत्तमैः धातुभिर्मण्डितशैलो विविधैर्हिमवानिव एकावलीमध्यगतं तरलं पाटलप्रभं विपुलेनोरसाभिभ्रत कौस्तुभस्य सहोदरम् आघूर्णिततरङ्गौघः कालिकानिलसङ्कुलः उद्वर्तितमहाग्राहः सम्भ्रान्तोरगराक्षसः देवतानां स्वरूपाभिः नानारूपाभिरीश्वरः गङ्गासिन्धुप्रधानाभिरापगाभिः समावृतः सागरसमुपक्रम्य पूर्वमामन्त्रवीर्यवान् अब्रवीत् प्राञ्जलिर्वाक्यं राघवं शरपाणिनं पृथिवी वायुराकाशमापो ज्योतिष राघव स्वभावे सौम्य तिष्ठन्ति शाश्वतं मार्गमाश्रिताः तत्स्वभावो ममाप्येष यदगाधोऽहमप्लवः विकारस्तु भवेद्बाध एतत्ते वेदयाम्यहं न कामान्न च लोभाद्वा न भयात् पार्थिवात्मजा ग्राहनक्राकुलजलं स्तम्भयेयं कथञ्चन विधास्य येन गन्तासि विषहिष्ये ह्यहं तथा ग्राहा न प्रहरिष्यन्ति यावत् सेना तरिष्यति हरीणान्तरणे राम करिष्यामि यथास्थलं तमब्रवीत् तदा राम उद्यतो हि नदीपते अमोघोऽयं महाबाणः कस्मिन् देशे निपात्यतां रामस्य वचनं श्रुत्वा तञ्च दृष्ट्वा महाशरं महोदधिर्महातेजा राघवं वाक्यमब्रवीत् उत्तरेणावकाशोऽस्ति कश्चित् पुण्यतमो मम द्रुमकुल्य इति ख्यातो लोकोख्यातो यथा भवान् उग्रदर्शनकर्माणो बहवस्तत्र दस्यवः आभीरप्रमुखाः पापाः पिबन्ति सलिलं मम तैस्तु संस्पर्शनं पापैर्न सहे पापकर्मभिः अमोघः क्रियतां राम तत्र तेषु शरोत्तमः तस्य तद्वचनं श्रुत्वा सागरस्य महात्मनः मोमोच तं शरन्दीप्तं वीरः सागरदर्शनात् तेन तन्मरुकान्तारं पृथिव्यां खलु विश्रुतं निपातितः शरो यत्र दीप्ता शनिसमप्रभः नानाद च तदा तत्र वसुधा शल्यपीडिता तस्माद्व्रणमुखात्तोयमुत्पपात रसातलात् स बभूव तदा कूपो व्रण इत्यविश्रुतः सततं चोत्थितन्तोऽयं समुद्रस्येव दृश्यते अवदारणशब्दश्च दारुणः समपद्यत तस्मात्तद्बाणपातेन त्वापः कुक्षिष्व शोषयत विख्यातं दृशलोकेषु मरुकान्तारमेव तत् शोषयित्वा ततः कुक्षिं रामो दशरथात्मजः वरं तस्मै ददौ विद्वान् मरविक्रमः
पाशव्यश्चाल्परोगश्च फलमूलरसायुतः बहुस्नेहो बहुक्षीरः सुगन्धिर्विविधौषधः एवमेतैर्गुणैर्युक्तो बहुभिः सततं मरुः रामस्य वरदानाच्च शिवः पन्था बभूवः तस्मिन् दग्धे तदा कुक्षौ समुद्रस्सरितां पतिः राघवं सर्वशास्त्रज्ञमिदं वचनमब्रवीत् अयं सौम्य नलो नाम तनुजो विश्वकर्मणः पित्रा दत्तवरः श्रीमान् प्रतिमो विश्वकर्मणा येष सेतुं महोत्साहः करोतु मयि वानरः तमहं धारयिष्यामि तथा ह्येष यथा पिता एवमुक्त्वा दधिर्नष्टः समुत्थाय नलस्तदा अब्रवीद्वानरश्रेष्ठो वाक्यं रामं महाबलः अहं सेतुं करिष्यामि विस्तीर्णे वरुणालये पितुः सामर्थ्यमास्थाय तत्त्वमाह महोदधिः दण्ड एव वरो लोके पुरुषस्येति मे मतिः धिक् क्षमामकृतज्ञेषु स्वान्त्वं दानमथापि वा अयं हि सागरो भीमः सेतुकर्म दिदृक्षया दादौ दण्डभयाद्गाथं राघवाय महोदधिः माम मातुर्वरो दत्तो मन्तरे विश्वकर्मणा मया तु सदृशः पुत्रस्तव देवी भविष्यति औरसस्तस्य पुत्रोऽहं सदृशो विश्वकर्मणा स्मारितोऽस्म्यहमेतेन तत्त्वमाह महोदधिः न चाप्यहमनुक्तो वै प्रब्रूयामात्मनो गुणान् समर्थश्चाप्यहं सेतुं कर्तुं वै वरुणालये काममद्यैव बध्नन्तु सेतुं वानरपुङ्गवाः ततोऽतिसृष्टा रामेण सर्वतो हरियूथपाः अभिभेतुर्महारण्यमृट्टाशतसहस्रशः ते नगान्नगसङ्काशाशाखा मृगगणशभाः बभञ्झुर्वानरास्तत्र प्राचकर्षुश्च सागरं ते सालैश्चाश्वकर्णैश्च धवैर्वंशैश्च वानराः कूटजैरर्जुनैस्तालैस्तिलकैस्तिनीचैरपि बिल्वैश्च सप्तपर्णैश्च कर्णिकारैश्च पुष्पितैः चूतैश्च शोकवृक्षैश्च सागरं समपूरयन् समूलांश्च विमूलांश्च पादपान् हरिसत्तमाः इन्द्रकेतूनिवोद्यम्य प्रजह्रुर्हरयुस्तरन् तालान् दाडिमगुल्मांश्च नारिकेलान् विभीतकान् बकुलान् खादिरान् निम्बान् समाजक्रुः समन्ततः हस्तिमात्रान् महाकायाः पाषाणांश्च महाबलाः पर्वतांश्च समुत्पट्य यत्नैः परिवहन्ति च प्रक्षिप्य माणैरचलैः सहसा जलमुद्धतं समुत्पतितमाकाशमुपासर्पततस्ततः समुद्रं क्षोभयामासुर्वानराश्च समन्ततः सूत्राण्यन्येऽपगृह्णन्ति व्यायतं शतयोजनं दशयोजनविस्तारं शतयोजनमायतं नलश्चक्रे महासेतुं मध्ये नदनदीपतेः स तथा क्रियते सेतुर्वानरैर्घोरकर्मभिः दण्डानन्येऽपगृह्णन्ति विचिन्वन्ति तथा परे वानराश्शतशस्तत्र रामस्याज्ञापुरःसराः मेघाभैः पर्वताग्रैश्च तृणैः काश्मैर्बबन्धिरे पुष्पिताग्रैश्च तरुभिः सेतुं बध्नन्ति वानराः पाषाणांश्च गिरिप्रख्यान् गिरीणां शिखराणि च दृश्यन्ते परिधावन्तो गृह्य वारणसन्निभाः शिलानां क्षिप्यमाणानां शैलानां च निपात्यतां बभूव तुमुलशब्दस्तदा तस्मिन् महोदधौ कृतानि प्रथमेनाह्ना योजनानि 14 प्राहृष्टैर्गजसङ्काशैस्त्वरमाणैः प्लवङ्गमैः द्वितीयेन तथा चाह्ना योजनानि तु 20 कृतानि प्लवगैस्तूर्णं भीमकायैर्महाबलैः अह्ना तृतीयेन तथा योजनानि कृतानि तु त्वरमाणैर्महाकायैरेकविंशतिरेव च चतुर्थेन तथा चाह्ना 22 रथापि वा योजनानि महावेगैः कृतानि त्वरितैस्तुतैः पञ्चमेन तथा चाह्ना प्लवगैः क्षिप्रकारिभिः योजनानि 23 सुवेलमधिकृत्य वै स वानरवरश्रीमान् विश्वकर्मात्मजो बली बबन्धसागरे सेतुं यथा चास्य पिता तथा स नलेन कृतस्सेतुः सागरे मकरालये शुशुभे सुभगश्रीमान् सात्वीपथ इवाम्बरे ततो देवास गन्धर्वाः सिद्धाश्च परमश्रयः आगम्य गगने तस्थुर्द्रष्टुकामस्तदद्भुतं दशयोजनविस्तीर्णं शतयोजनमायतं तादृशुर्देवगन्धर्वा नलसेतुं सुदुष्करम् अप्लवन्तः प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः तदचिन्त्यमसह्यञ्च अद्भुतं रोमहर्षणं तादृशुः सर्वभूतानि सागरे सेतुबन्धनं तानि कोटिसहस्राणि वानराणां महोजसां बध्नन्तः सागरे सेतुं जग्मुः पारं महोदधेः विशालसुकृतश्रीमान् स्वभूमिः सुसमाहितः अशोभतमहासेतुः सीमन्त इव सागरे ततः पारे समुद्रस्य गदापाणिर्विभीषणः परेषामभिघातार्थमतिष्ठत् सचिवैः सह सुग्रीवस्तु ततः प्राह रामं सत्यपराक्रमं
हनुमन्तं तुमारोह अंगदं चापि लक्ष्मणः अयं हि विपुलो वीर सागरो मकरालयः वैहायसौ युवामेतौ वानरौ तारयिष्यतः आग्रतस्तस्य सैन्यस्य श्रीमान् रामस्य लक्ष्मणः जगामधन्वी धर्मात्मा सुग्रीवेण समन्वितः अन्ये मध्ये न गच्छन्ति पार्श्वतोऽन्ये प्लवङ्गमाः सलिले प्रापतन्त्यन्ये मार्गमन्ये न लेभिरे केचिद्वैह्यायसगताः सुपर्णा इव पप्लवोः घोषेण महता तस्य सिन्दोर्घोषं समच्छ्रितं भीममन्तर्दधे भीमा तरन्ति हरिवाहिनी वानराणां हि सा तीर्णा वाहिनी नलसेतुना तीरे निविविशेराज्ञो बहुमूलफलोदके तदद्भुतं राघवकर्मदुष्करं समीक्ष्य देवाः सह सिद्धचारणैः उपेत्य रामं सहसा महर्षिभिः समभ्यषिञ्चन् सुशुभैर्जलैः पृथक् जयस्व शत्रून्नरदेवमेदिनीं ससागरां पालय शाश्वती समाः इतीव रामं नरदेव सत्कृतं शुभैर्वचोभिर्विविधैर्पूजयन् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे सेतुबन्धो नाम 22 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।